श्री विष्णु अष्टोत्तरशतनाम। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री क्षेत्रक्षेत्राज्ञाय नमः। ॐ श्री केशवाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री ऋषिकेशाय नमः। ॐ श्री पद्मनाभाय नमः। ॐ श्री विश्वकर्मणे नमः। ॐ श्री कृष्णाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सुरेशाय नमः। ॐ श्री सर्वदर्शनाय नमः। ॐ श्री सर्वेश्वराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री पुण्डरीकाक्षाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री जनार्दनाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री चतुर्भुजाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री माधवाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री गोविन्दाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री विश्वात्मने नमः। ॐ श्री सहस्रात्राय नमः। ॐ श्री नारायणाय नमः। ॐ श्री सिद्धसङ्कल्पयाय नमः। ॐ श्री महेन्द्राय नमः। ॐ श्री वामनाय नमः। ॐ श्री अनन्तजिते नमः। ॐ श्री महीधराय नमः। ॐ श्री लक्ष्मीपतये नमः। ॐ श्री दामोदराय नमः। ॐ श्री कमलापतये नमः। ॐ श्री परमेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री धनेश्वराय नमः। ॐ श्री मुकुन्दाय नमः। ॐ श्री आनन्दाय नमः। ॐ श्री सत्यधर्माय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री चक्रगदाधराय नमः। ॐ श्री भगवते नमः। ॐ श्री शान्तिदाय नमः। ॐ श्री गोपतये नमः। ॐ श्री श्रीपतये नमः। ॐ श्री श्रीहरये नमः। ॐ श्री श्रीरघुनाथाय नमः। ॐ श्री कपिलेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री नरसिंहाय नमः। ॐ श्री रामाय नमः। ॐ श्री हयग्रीवाय नमः। ॐ श्री शोकनाशनाय नमः। ॐ श्री विशुद्धात्मने नमः। ॐ श्री केशवाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री क्षेत्रक्षेत्राज्ञाय नमः। ॐ श्री केशवाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री। पद्मनाभाय नमः। ॐ श्री विश्वकर्मणे नमः। ॐ श्री कृष्णाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सुरेशाय नमः। ॐ श्री सर्वदर्शनाय नमः। ॐ श्री सर्वेश्वराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री पुण्डरीकाक्षाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री जनार्दनाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री चतुर्भुजाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री माधवाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री गोविन्दाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री विश्वात्मने नमः। ॐ श्री सहस्रात्राय नमः। ॐ श्री नारायणाय नमः। ॐ श्री सिद्धसङ्कल्पयाय नमः। ॐ श्री महेन्द्राय नमः। ॐ श्री वामनाय नमः। ॐ श्री अनन्तजिते नमः। ॐ श्री महीधराय नमः। ॐ श्री लक्ष्मीपतये नमः। ॐ श्री दामोदराय नमः। ॐ श्री कमलापतये नमः। ॐ श्री परमेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री धनेश्वराय नमः। ॐ श्री मुकुन्दाय नमः। ॐ श्री आनन्दाय नमः। ॐ श्री सत्यधर्माय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री चक्रगदाधराय नमः। ॐ श्री भगवते नमः। ॐ श्री शान्तिदाय नमः। ॐ श्री गोपतये नमः। ॐ श्री श्रीपतये नमः। ॐ श्री श्रीहरये नमः। ॐ श्री श्रीरघुनाथाय नमः। ॐ श्री कपिलेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री नरसिंहाय नमः। ॐ श्री रामाय नमः। ॐ श्री हयग्रीवाय नमः। ॐ श्री शोकनाशनाय नमः। ॐ श्री विशुद्धात्मने नमः। ॐ श्री केशवाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री क्षेत्रक्षेत्राज्ञाय नमः। ॐ श्री केशवाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री ऋषिकेशाय नमः। ॐ श्री पद्मनाभाय नमः। ॐ श्री विश्वकर्मणे नमः। ॐ श्री कृष्णाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सुरेशाय नमः। ॐ श्री सर्वदर्शनाय नमः। ॐ श्री सर्वेश्वराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री पुण्डरीकाक्षाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री जनार्दनाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री चतुर्भुजाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री माधवाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री गोविन्दाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री विश्वात्मने नमः। ॐ श्री सहस्रात्राय नमः। ॐ श्री नारायणाय नमः। ॐ श्री सिद्धसङ्कल्पयाय नमः। ॐ श्री महेन्द्राय नमः। ॐ श्री वामनाय नमः। ॐ श्री अनन्तजिते नमः। ॐ श्री महीधराय नमः। ॐ श्री लक्ष्मीपतये नमः। ॐ श्री दामोदराय नमः। ॐ श्री कमलापतये नमः। ॐ श्री परमेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री धनेश्वराय नमः। ॐ श्री मुकुन्दाय नमः। ॐ श्री आनन्दाय नमः। ॐ श्री सत्यधर्माय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री चक्रगदाधराय नमः। ॐ श्री भगवते नमः। ॐ श्री शान्तिदाय नमः। ॐ श्री गोपतये नमः। ॐ श्री श्रीपतये नमः। ॐ श्री श्रीहरये नमः। ॐ श्री श्रीरघुनाथाय नमः। ॐ श्री कपिलेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री नरसिंहाय नमः। ॐ श्री रामाय नमः। ॐ श्री हयग्रीवाय नमः। ॐ श्री शोकनाशनाय नमः। ॐ श्री विशुद्धात्मने नमः। ॐ श्री केशवाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री क्षेत्रक्षेत्राज्ञाय नमः। ॐ श्री केशवाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री ऋषिकेशाय नमः। ॐ श्री पद्मनाभाय नमः। ॐ श्री विश्वकर्मणे नमः। ॐ श्री कृष्णाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सुरेशाय नमः। ॐ श्री सर्वदर्शनाय नमः। ॐ श्री सर्वेश्वराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री पुण्डरीकाक्षाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री जनार्दनाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री चतुर्भुजाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री उपेन्द्राय नमः। ॐ ॐ श्री माधवाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री गोविन्दाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री विश्वात्मने नमः। ॐ श्री सहस्रात्राय नमः। ॐ श्री नारायणाय नमः। ॐ श्री सिद्धसङ्कल्पयाय नमः। ॐ श्री महेन्द्राय नमः। ॐ श्री वामनाय नमः। ॐ श्री अनन्तजिते नमः। ॐ श्री महीधराय नमः। ॐ श्री लक्ष्मीपतये नमः। ॐ श्री दामोदराय नमः। ॐ श्री कमलापतये नमः। ॐ श्री परमेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री धनीश्वराय नमः। ॐ श्री मुकुन्दाय नमः। ॐ श्री आनन्दाय नमः। ॐ श्री सत्यधर्माय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री चक्रगदाधराय नमः। ॐ श्री भगवते नमः। ॐ श्री शान्तिदाय नमः। ॐ श्री गोपतये नमः। ॐ श्री श्रीपतये नमः। ॐ श्री श्रीहरये नमः। ॐ श्री श्रीरघुनाथाय नमः। ॐ श्री कपिलेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री नरसिंहाय नमः। ॐ श्री रामाय नमः। ॐ श्री हयग्रीवाय नमः। ॐ श्री शोकनाशनाय नमः। ॐ श्री विशुद्धात्मने नमः। ॐ श्री केशवाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री क्षेत्रक्षेत्राज्ञाय नमः। ॐ श्री केशवाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री ऋषिकेशाय नमः। ॐ श्री पद्मनाभाय नमः। ॐ श्री विश्वकर्मणे नमः। ॐ श्री कृष्णाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सुरेशाय नमः। ॐ श्री सर्वदर्शनाय नमः। ॐ श्री सर्वेश्वराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री पुण्डरीकाक्षाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री जनार्दनाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री चतुर्भुजाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री माधवाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री गोविन्दाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री विश्वात्मने नमः। ॐ श्री सहस्रात्राय नमः। ॐ श्री नारायणाय नमः। ॐ श्री सिद्धसङ्कल्पयाय नमः। ॐ श्री महेन्द्राय नमः। ॐ श्री वामनाय नमः। ॐ श्री अनन्तजिते नमः। ॐ श्री महीधराय नमः। ॐ श्री लक्ष्मीपतये नमः। ॐ श्री दामोदराय नमः। ॐ श्री कमलापतये नमः। ॐ श्री परमेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री धनेश्वराय नमः। ॐ श्री मुकुन्दाय नमः। ॐ श्री आनन्दाय नमः। ॐ श्री सत्यधर्माय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री चक्रगदाधराय नमः। ॐ श्री भगवते नमः। ॐ श्री शान्तिदाय नमः। ॐ श्री गोपतये नमः। ॐ श्री श्रीपतये नमः। ॐ श्री श्रीहरये नमः। ॐ श्री श्रीरघुनाथाय नमः। ॐ श्री कपिलेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री नरसिंहाय नमः। ॐ श्री रामाय नमः। ॐ श्री हयग्रीवाय नमः। ॐ श्री शोकनाशनाय नमः। ॐ श्री विशुद्धात्मने नमः। ॐ श्री केशवाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री क्षेत्रक्षेत्राज्ञाय नमः। ॐ श्री केशवाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री ऋषिकेशाय नमः। ॐ श्री पद्मनाभाय नमः। ॐ श्री विश्वकर्मणे नमः। ॐ श्री कृष्णाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सुरेशाय नमः। ॐ श्री सर्वदर्शनाय नमः। ॐ श्री सर्वेश्वराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री पुण्डरीकाक्षाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री जनार्दनाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री चतुर्भुजाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री माधवाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री गोविन्दाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री विश्वात्मने नमः। ॐ श्री सहस्रात्राय नमः। ॐ श्री नारायणाय नमः। ॐ श्री सिद्धसङ्कल्पयाय नमः। ॐ श्री महेन्द्राय नमः। ॐ श्री वामनाय नमः। ॐ श्री अनन्तजिते नमः। ॐ श्री महीधराय नमः। ॐ श्री लक्ष्मीपतये नमः। ॐ श्री दामोदराय नमः। ॐ श्री कमलापतये नमः। ॐ श्री परमेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री धनेश्वराय नमः। ॐ श्री। मुकुन्दाय नमः। ॐ श्री आनन्दाय नमः। ॐ श्री सत्यधर्माय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री चक्रगदाधराय नमः। ॐ श्री भगवते नमः। ॐ श्री शान्तिदाय नमः। ॐ श्री गोपतये नमः। ॐ श्री श्रीपतये नमः। ॐ श्री श्रीहरये नमः। ॐ श्री श्रीरघुनाथाय नमः। ॐ श्री कपिलेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री नरसिंहाय नमः। ॐ श्री रामाय नमः। ॐ श्री हयग्रीवाय नमः। ॐ श्री शोकनाशनाय नमः। ॐ श्री विशुद्धात्मने नमः। ॐ श्री केशवाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री क्षेत्रक्षेत्राज्ञाय नमः। ॐ श्री केशवाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री ऋषिकेशाय नमः। ॐ श्री पद्मनाभाय नमः। ॐ श्री विश्वकर्मणे नमः। ॐ श्री कृष्णाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सुरेशाय नमः। ॐ श्री सर्वदर्शनाय नमः। ॐ श्री सर्वेश्वराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री पुण्डरीकाक्षाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री जनार्दनाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री चतुर्भुजाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री माधवाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री गोविन्दाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री विश्वात्मने नमः। ॐ श्री सहस्रात्राय नमः। ॐ श्री नारायणाय नमः। ॐ श्री सिद्धसङ्कल्पयाय नमः। ॐ श्री महेन्द्राय नमः। ॐ श्री वामनाय नमः। ॐ श्री अनन्तजिते नमः। ॐ श्री महीधराय नमः। ॐ श्री लक्ष्मीपतये नमः। ॐ श्री दामोदराय नमः। ॐ श्री कमलापतये नमः। ॐ श्री परमेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री धनेश्वराय नमः। ॐ श्री मुकुन्दाय नमः। ॐ श्री आनन्दाय नमः। ॐ श्री सत्यधर्माय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री चक्रगदाधराय नमः। ॐ श्री भगवते नमः। ॐ श्री शान्तिदाय नमः। ॐ श्री गोपतये नमः। ॐ श्री श्रीपतये नमः। ॐ श्री श्रीहरये नमः। ॐ ॐ श्री श्रीरघुनाथाय नमः। ॐ श्री कपिलेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री नरसिंहाय नमः। ॐ श्री रामाय नमः। ॐ श्री हयग्रीवाय नमः। ॐ श्री शोकनाशनाय नमः। ॐ श्री विशुद्धात्मने नमः। ॐ श्री केशवाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री क्षेत्रक्षेत्राज्ञाय नमः। ॐ श्री केशवाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री ऋषिकेशाय नमः। ॐ श्री पद्मनाभाय नमः। ॐ श्री विश्वकर्मणे नमः। ॐ श्री कृष्णाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सुरेशाय नमः। ॐ श्री सर्वदर्शनाय नमः। ॐ श्री सर्वेश्वराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री पुण्डरीकाक्षाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री जनार्दनाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री चतुर्भुजाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री माधवाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री गोविन्दाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री विश्वात्मने नमः। ॐ श्री सहस्रात्राय नमः। ॐ श्री नारायणाय नमः। ॐ श्री सिद्धसङ्कल्पयाय नमः। ॐ श्री महेन्द्राय नमः। ॐ श्री वामनाय नमः। ॐ श्री अनन्तजिते नमः। ॐ श्री महीधराय नमः। ॐ श्री लक्ष्मीपतये नमः। ॐ श्री दामोदराय नमः। ॐ श्री कमलापतये नमः। ॐ श्री परमेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री धनेश्वराय नमः। ॐ श्री मुकुन्दाय नमः। ॐ श्री आनन्दाय नमः। ॐ श्री सत्यधर्माय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री चक्रगदाधराय नमः। ॐ श्री भगवते नमः। ॐ श्री शान्तिदाय नमः। ॐ श्री गोपतये नमः। ॐ श्री श्रीपतये नमः। ॐ श्री श्रीहरये नमः। ॐ श्री श्रीरघुनाथाय नमः। ॐ श्री कपिलेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री नरसिंहाय नमः। ॐ श्री रामाय नमः। ॐ श्री हयग्रीवाय नमः। ॐ श्री शोकनाशनाय नमः। ॐ श्री विशुद्धात्मने नमः। ॐ श्री केशवाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री क्षेत्रक्षेत्राज्ञाय नमः। ॐ श्री केशवाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री ऋषिकेशाय नमः। ॐ श्री पद्मनाभाय नमः। ॐ श्री विश्वकर्मणे नमः। ॐ श्री कृष्णाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सुरेशाय नमः। ॐ श्री सर्वदर्शनाय नमः। ॐ श्री सर्वेश्वराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री पुण्डरीकाक्षाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री जनार्दनाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री चतुर्भुजाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री माधवाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री गोविन्दाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री विश्वात्मने नमः। ॐ श्री सहस्रात्राय नमः। ॐ श्री नारायणाय नमः। ॐ श्री सिद्धसङ्कल्पयाय नमः। ॐ श्री महेन्द्राय नमः। ॐ श्री वामनाय नमः। ॐ श्री अनन्तजिते नमः। ॐ श्री महीधराय नमः। ॐ श्री लक्ष्मीपतये नमः। ॐ श्री दामोदराय नमः। ॐ श्री कमलापतये नमः। ॐ श्री परमेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री धनेश्वराय नमः। ॐ श्री मुकुन्दाय नमः। ॐ श्री आनन्दाय नमः। ॐ श्री सत्यधर्माय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री चक्रगदाधराय नमः। ॐ श्री भगवते नमः। ॐ श्री शान्तिदाय नमः। ॐ श्री गोपतये नमः। ॐ श्री श्रीपतये नमः। ॐ श्री श्रीहरये नमः। ॐ श्री श्रीरघुनाथाय नमः। ॐ श्री कपिलेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री नरसिंहाय नमः। ॐ श्री रामाय नमः। ॐ श्री हयग्रीवाय नमः। ॐ श्री शोकनाशनाय नमः। ॐ श्री विशुद्धात्मने नमः। ॐ श्री केशवाय नमः। ॐ श्री धनञ्जयाय नमः। ॐ श्री विष्णवे नमः। ॐ श्री परमात्मने नमः। ॐ श्री विराटपुरुषाय नमः। ॐ श्री क्षेत्रक्षेत्राज्ञाय नमः। ॐ श्री केशवाय नमः। ॐ श्री पुरुषोत्तमाय नमः। ॐ श्री ईश्वराय नमः। ॐ श्री ऋषिकेशाय नमः। ॐ श्री पद्मनाभाय नमः। ॐ श्री विश्वकर्मणे नमः। ॐ श्री कृष्णाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री हिरण्यगर्भाय नमः। ॐ श्री सुरेशाय नमः। ॐ श्री सर्वदर्शनाय नमः। ॐ श्री सर्वेश्वराय नमः। ॐ श्री अच्युताय नमः। ॐ श्री वासुदेवाय नमः। ॐ श्री पुण्डरीकाक्षाय नमः। ॐ श्री नरनारायणाय नमः। ॐ श्री जनार्दनाय नमः। ॐ श्री लोकाध्यक्षाय नमः। ॐ श्री चतुर्भुजाय नमः। ॐ श्री धर्माध्यक्षाय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री माधवाय नमः। ॐ श्री महाबलाय नमः। ॐ श्री गोविन्दाय नमः। ॐ श्री प्रजापतये नमः। ॐ श्री विश्वात्मने नमः। ॐ श्री सहस्रात्राय नमः। ॐ श्री नारायणाय नमः। ॐ श्री सिद्धसङ्कल्पयाय नमः। ॐ श्री महेन्द्राय नमः। ॐ श्री वामनाय नमः। ॐ श्री अनन्तजिते नमः। ॐ श्री महीधराय नमः। ॐ श्री लक्ष्मीपतये नमः। ॐ श्री दामोदराय नमः। ॐ श्री कमलापतये नमः। ॐ श्री परमेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री धनेश्वराय नमः। ॐ श्री मुकुन्दाय नमः। ॐ श्री आनन्दाय नमः। ॐ श्री सत्यधर्माय नमः। ॐ श्री उपेन्द्राय नमः। ॐ श्री चक्रगदाधराय नमः। ॐ श्री भगवते नमः। ॐ श्री शान्तिदाय नमः। ॐ श्री गोपतये नमः। ॐ श्री श्रीपतये नमः। ॐ श्री श्रीहरये नमः। ॐ श्री श्रीरघुनाथाय नमः। ॐ श्री कपिलेश्वराय नमः। ॐ श्री वराहय नमः। ॐ श्री नरसिंहाय नमः। ॐ श्री रामाय नमः। ॐ श्री हयग्रीवाय नमः। ॐ श्री शोकनाशनाय नमः। ॐ श्री विशुद्धात्मने नमः। ॐ श्री केशवाय नमः। ॐ श्री धनञ्जयाय नमः।